देवा आशागमन्निहा भद्रं कर्णेभिः शृणुयामदेवः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वा ध्वंसस्तनोभिर्वशेमहि देवहितं यदायुः शतमिन्नुशरदौ अञ्जिरेव यदान्यशरः जर्षं तनूनां महापुरा सौजकपितरौ भवन्ति मानो मध्याजे विखचर्युगन्तः अदिप्रजौरदितृगन् तर्क्षमदितृशमाता सपितः सपुत्रा विश्वेदेवा अदितिः पञ्चजना अदितृजातमदिजनितं महजौः शान्तिरन् तर्क्षगुं शान्तिः पृथ्वी शान्तिरापः शान्तिरोगजयः शान्तिः वनस्पतयः शान्तिर्विश्वेदेवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्ति शान्तिरेव शान्तिः साम शान्तिरेधिः जतो यतः समेहते ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो अभयं नः पशुभ्यः भीमानि देव सवितरिता पराशुवा यदन्तन् आशुवः श्रीमन्महागणाधिपतये